જય શ્રી સ્વામિનારાયણ। આવો સૌ સાથે મળી ઘરે બેઠા લાભાન્વિત થઈએ। આપણ સર્વેને ભગવાન શ્રી હરિમાં પ્રીતિ થાય, તેમના સ્વરૂપની દ્રઢતા થાય, આપણું જીવન ધર્મ જ્ઞાન વૈરાગ્ય ભક્તિથી સભર બને અને ભગવાન શ્રી હરિની પ્રસન્નતાના પાત્ર બનીએ। તેમજ વિશ્વ શાંતિ અને કોરોના મહામારી નિવારણ અર્થે તીર્થધામ સરદારને આંગણે ઉજવાયેલ શ્રી સ્વામિનારાયણ સંપ્રદાયના મહાન ગ્રંથરાજ શ્રીમદ સત્સંગી જીવન હોમાત્મક યજ્ઞ અનુષ્ઠાન પૂજ્ય સદ્ગુરુ સ્વામી શ્રી નિત્ય સ્વરૂપદાસજીના પાવન સાનિધ્યમાં વિદ્વાન સંતો દ્વારા સંસ્કૃત શ્લોક ગાન સાથે શાસ્ત્રોક્ત વેદોક્ત વિધિ સહ યોજાયેલ દ્વિમાસિક પાઠ પારાયણને માણીએ અને આપણે ઘરે બેઠા પુષ્પ અક્ષત વડે આહુતિ આપીએ। હરિ ઓમ સહસ્રશીર્ષા પુરુષઃ સહસ્રાક્ષઃ સહસ્રપાત સભૂમિકો સર્વતસ પ્રતિપાદ્યતિષ્ઠદશાંગુલમ પુરુષ એવેતકો સર્વં જદભૂतं જષ્ટ ભાવ્યમ ભૂતામૃતત્વશેષાનો જતન્નેનાતિરોહતિ એતાવાનસ્ય મહિમાતો જાયાશ્ચ પુરુષઃ પાદોસ્ય વિશ્વાભૂતાનિ ત્રિપાદસ્યામૃतं દિવિ ત્રિપાદોર્ધ્વ ઉદેત પુરુષઃ પાદોસ્યેહા ભવત પુનઃ તતો વિખ્વં વ્યક્રામત્સાશનાનશને અભિ તતો વિરાડ જાયત વિરાજો અધિપુરુષઃ સજાતો અત્યરિષ્ટત પશ્ચાદ ભૂમિમતો પુરઃ તસ્માદ્ધગ્યાત સર્વહૂતઃ સંભૃતં પ્રિખદાજ્યમ પશુંસ્તાશ્ચક્રે વાયવ્યાનારણ્ય ગ્રામ્યાશ્ચ યે તસ્માદ્ધગ્યાત સર્વહૂતરીચઃ સમાની જગ્નીરે છંદાગુસી જગ્નીરે મયા કૃષ્ણેન નિહતાઃ સાર્જુનેન રણેષુ યે પ્રાવર્તયિષાન્ત્યસુરા સ્થિત્વધર્મં યદાક્ષિતો ધર્મદેવા તદા ભક્તાદ અહં નારાયણો મુનિઃ જનિષે કૌશલે દેશે ભૂમો હિ સામગો દ્વિજઃ મુનિશાપાનૃતાં પ્રાપ્તા નૃષિંસ્તાત તથોદ્ધવમ તતો વીતાસુરેભ્યોऽહં સદ્ધર્મં સ્થાપયન જ સદ્ધર્મં સ્થાપયન જ। બોલો સ્વામિનારાયણ ભગવાનની જય, શ્રી હરિકૃષ્ણ મહારાજની જય, શ્રી રાધારમણ દેવની જય, શ્રી લક્ષ્મીનારાયણ દેવની જય, શ્રી નરનારાયણ દેવની જય, શ્રી ગોપીનાથજી મહારાજની જય, શ્રી મદન મોહનજી મહારાજની જય, શ્રી કષ્ટભંજન દેવની જય। अथ द्वितीय प्रकरणे पंचदशोऽध्यायः। श्री नारायण मुनिरुवाच स्वामिनारायणाय स्वाहा। दक्ष दुर्वाससो विप्र कथा मानाभिभूतयोः श्रव्यामवश्यं धार्यां च हृदि सद्भिर्वदाम्यथ। स्वामिनारायणाय स्वाहा। पुरा भागीरथी तीरे चक्रुर्विश्वजो मखं तत्र देवाश्च देव्यश्च मुनयोऽप्यासताखिलाः। स्वामिनारायणाय स्वाहा। दक्षः प्रजापतिस्तत्र सहसार्क इवागमत्
योऽभिषिक्तः प्रजेशानामाधिपत्ये विरिञ्जिनः स्वामिनारायणाय स्वाहा ततोऽभिमन्यमानः स्वं सर्वतोऽधिकमेव सः सभायां मानितो देवैर्नत्वा विधिमुपाविशत् स्वामिनारायणाय स्वाहा स पश्यन्न भीतो देवा नासीनं शिवमेक्षत एकाग्रण्यं ब्रह्मणि प्राप्तं वासुदेवे निजात्मनः स्वामिनारायणाय स्वाहा अकृतप्रणतिं तं च ज्ञात्वा दक्षोऽतिमानवान् शपमानश्च कोपात्तं देवादीन् इदमाह सः स्वामिनारायणाय स्वाहा न मत्सरा न चाज्ञानात् किंश्चित् देवा वदाम्यहं किन्तु सामान्यतो वृत्तं साधूनां कथयामि वः स्वामिनारायणाय स्वाहा इत्यादिमान् स्वस्य साधुतां दर्शयित्वा सुरांश्चक्रे गर्हणां शङ्करस्य सह स्वामिनारायणाय स्वाहा लोकपालयशो हन्ता निर्लज्जः शङ्करो ह्ययं सन्मर्यादां समुल्लङ्घ्य स्तब्धोऽस्मानमवन्यते स्वामिनारायणाय स्वाहा झामातृत्वात्तु शिष्यो मे गुरुं वाचापि मामसौ प्रत्युत्थानाभिवादार्हं सदस्यादृतवान्न वै स्वामिनारायणाय स्वाहा मर्कटाक्षः क्रियाहीनो भूतसङ्गी दिगम्बरः श्मशानवासी मुण्डस्त्रकचिता भस्मानुलेपनः स्वामिनारायणाय स्वाहा अशिवाय शिवाख्याय नष्टशौचाय दुहृदे दत्ता मया निच्छतापि कन्यास्मै विधिचोदनात् स्वामिनारायणाय स्वाहा सोऽयं भूरि दुराचारो यज्ञे भागं न शङ्करः प्राप्नोत्वीति क्रुधा शप्त्वा दक्षस्त्वं स्वालयं ययो स्वामिनारायणाय स्वाहा शप्त्वा शिवं वृजन्तं तं नन्दिकेशशाप च दक्षोस्तत्त्वविमुखो बस्त्यास्यो वपुरात्मधीः स्वामिनारायणाय स्वाहा इति शप्त्वा प्रजाध्यक्षं ततो नन्दितपाश्रितान् विप्रानपि क्रुधा सर्वान् शशापारुणलोचनः स्वामिनारायणाय स्वाहा वेदवादेषु मुह्यन्तु सर्वभक्ष्याद्विजातयः वृत्यै विद्याव्रतधरा याचका विचरन्त्विह स्वामिनारायणाय स्वाहा इति विप्राश्चपतं तं वेदिकानपि नन्दिनं वीक्ष्य क्रुद्धो भृगुः सेवान्न शपद्दारुणो मुनिः स्वामिनारायणाय स्वाहा भवव्रतधरा ये च तान् समनुव्रताः पाषण्डिनस्ते भवन्तु सच्छास्त्रपरिपन्थिनः स्वामिनारायणाय स्वाहा नष्टशौचा मूढधियो जटा भस्मास्तिधारिणः विशन्तु शिवदीक्षायां यत्र देवं सुरासवं स्वामिनारायणाय स्वाहा शपत्येवं भृगौ शैवान् विमनाः शङ्करस्ततः उत्थाय कैलासमगात् पार्षदेहि सहितो निजैः स्वामिनारायणाय स्वाहा अथ कोऽपि मखं कर्तुं रुद्रभागं विना भुवि नाशकत्वापि देवोऽपि कालो याद्विमखो महान् स्वामिनारायणाय स्वाहा ततो दक्षः स्वयं यज्ञम् आरेभे माननष्टधीः शिवमेकमनाहूय युक्तो देवैस्तथर्षिभिः स्वामिनारायणाय स्वाहा अनादरं शङ्करस्य ज्ञात्वा ब्रह्मा तथाच्युतः अप्यादरात् स्वमाहूतो तन्मखं नेव जग्मतुः स्वामिनारायणाय स्वाहा दक्षेण कन्यापि निजा शङ्करद्वेषतः सती नाहूता कन्यकास्त्वन्याः समाहूताः सभर्तृकाः स्वामिनारायणाय स्वाहा विमानानि समारुह्य यान्तिर्गर्गनवर्त्मना सुराङ्गमनाः पीर्तुयज्ञं वीक्ष्य ह्यष्टाभवत् सती स्वामिनारायणाय स्वाहा अनाहूतापि सा पित्रा द्रष्टुं यज्ञमहोत्सवम् अत्युत्सुकोद्यता गन्तुं बभूवस्त्रेण धीवशात् स्वामिनारायणाय स्वाहा शङ्करेण निषिद्धापि युक्तिभिर्बहुधैव सा गणैर्कतिपयैर्युक्ता पितुर्यज्ञहठाद्ययो स्वामिनारायणाय स्वाहा शिवद्वेषवशात् दक्षो न तां दृष्ट्याप्यवैक्षत अनादृता ततः सापि तस्मै चुक्रोधमानिनी स्वामिनारायणाय स्वाहा अरुद्रभागं यज्ञं च वीक्ष्य दक्षं सतीरुषा निर्वर्त्स्य बहुधा देहं जहो सद्यः समाधिना स्वामिनारायणाय स्वाहा ततो रुद्रगणा दक्षं हन्तुम् अभ्यापतन् हितान् भृगुर्घातयितुं वह्नेर्देवान् समुदपादयत् स्वामिनारायणाय स्वाहा तेरुल्मुक्प्रहरणैर्रुभुसंज्ञैरितिस्ततः हन्यमाना रुद्रगणाः पलायमानमकुर्वत स्वामिनारायणाय स्वाहा एतं वृत्तान्तमखिलं कैलासे नारदशिवं समागत्यः तच्छ्रुत्वा भृशं क्रोधमवापसः स्वामिनारायणाय स्वाहा स्वजटायाः स उत्पाद्य वीरभद्रगणाधिपं
प्राह दक्षं स यज्ञं त्वं जह्यद्देवा विचारयन् स्वामिनारायणाय स्वाहा इत्याज्ञप्तो ययौ सद्यः सोऽपि दक्षमखं वृतः गणैरन्यधरां सर्वां कम्पयन् गिरिराडिव स्वामिनारायणाय स्वाहा तत्र गत्वा यज्ञकुण्डमुत्खन्य मण्डपादि च दग्ध्वा दक्षस्य तु शिरश्चित्वा वह्नो जुहावसः स्वामिनारायणाय स्वाहा तत्पक्षपातिनो देवान् ऋषिंश्चाप्युल्मुकादिभिः शैवाः सन्ताडयामासुर्मणिमत्प्रमुखा अपि स्वामिनारायणाय स्वाहा छिन्न भग्न प्रतीकास्ते चक्रुः सर्वे पलायनं कृतकार्या रुद्रगणाः कैलासं पुनराययुः स्वामिनारायणाय स्वाहा ततः काले बहुतिथे व्यतीतेऽखिलनिर्झरैः प्रार्थितेषानुग्रहेण छागास्यो जीवति स्म सः स्वामिनारायणाय स्वाहा माने नेत्थमनर्थो बुद्धक्षस्यापि प्रजापतेः शङ्करावज्ञया लोके गर्हणा चापि भूयसी स्वामिनारायणाय स्वाहा अथ दुर्वाससः साक्षात् रौद्रस्य च तपोनिधेः अपि मानात् पराभूतिं कथयामि शृणुद्विजः स्वामिनारायणाय स्वाहा अम्बरीषाभिधो राजा सूर्यवंश समुद्भवः सप्तद्वीपवतीं पृथ्वी पुराशासीन् महामतिः स्वामिनारायणाय स्वाहा हरिमीझे महायज्ञैः पितृवत्पालयन् प्रजाः नानाव्रतानि दानानि सोकरोद्धरितुष्टये स्वामिनारायणाय स्वाहा देवानामपि दुष्प्राप्यं स्वेश्वर्यं क्षणभङ्गुरं जानं विरक्तस्तत्रासो स्नेहं नारायणे व्यधात् स्वामिनारायणाय स्वाहा सतां समागमं कुर्वन् भक्तिं नवविधां हरो चकारेकमनास्तेन सन्तुतोष स वै भृशं स्वामिनारायणाय स्वाहा तुष्टः स तस्य रक्षार्थं चक्रं स्वीयं सुदर्शनं तत्पार्श्वे स्थापयामास सर्वारिष्टविनाशिनं स्वामिनारायणाय स्वाहा स एकदा तु नृपतिर्दधारद्वादशी व्रतं सामत्सरं मधुवने सभार्यः कृष्णतुष्टये स्वामिनारायणाय स्वाहा व्रतान्ते कार्तिके मासि त्रिरात्रं समुपोषितः हरेः कृत्वा महापूजां दद्दौ दानानि भूरिशः स्वामिनारायणाय स्वाहा द्वादश्यां ब्राह्मणान् सम्यक् तर्पयित्वेष्टभोजनैः करोति पारणां यावद्दुर्वासास्तावदाययौ स्वामिनारायणाय स्वाहा अतिथिं तमुपायातं प्रत्युत्थानासनादिभिः मानयित्वा भोजनार्थं प्रार्थयामास भूपतिः स्वामिनारायणाय स्वाहा तथेत्युक्त्वा मुनिः स्नातुं कालिन्दीमगमद्रुतं माद्याह्निकं कुर्वतोऽस्य विलम्बस्तत्र चाभवत् स्वामिनारायणाय स्वाहा द्वादश्यां पारयन् राजा मुनिं ज्ञात्वा विलम्बितं विप्रांशास्त्रविदो पृच्छत् कर्तव्यं स्वस्य सङ्कटे स्वामिनारायणाय स्वाहा ब्राह्मणातिक्रमे दोषो द्वादश्यां चाप्यपारणे अतो मयात्र किं कार्यम् इत्युक्तास्ते ब्रुवन् द्विजाः स्वामिनारायणाय स्वाहा त्वं पारयाम्भसा यस्माद्दशितं नाशितं च तत् इत्याज्ञप्तो द्विजः सोऽपि पारणामम्भसा व्यधात् स्वामिनारायणाय स्वाहा अथागतो मुनिर्ज्ञात्वा नृपतिं कृतपारणं स्वाग्रपूज्यत्वमानोत्थं क्रोधं प्राप्याब्रवीच्यतं स्वामिनारायणाय स्वाहा रे निर्दय श्रीमदान्ध विष्णव भक्ते शममानवन् निरङ्कुशः करोषि त्वं कामं धर्म व्यतिक्रमं स्वामिनारायणाय स्वाहा त्वं मामतिथि मायातम् आतिथ्येन निमन्त्रतत् अदत्वा भुक्तवांस्तस्य सद्यस्ते दर्शये फलं स्वामिनारायणाय स्वाहा इत्युक्त्वा रोषतां राक्षः कृत्यां कालानलोपमां स्वजटायाः स उत्पाट्य प्राहिणोत्तद्वधायतां स्वामिनारायणाय स्वाहा खड्गहस्ताम् आपतन्तीं वीक्ष्य तां नृपतिः स तु नश्वरं देहमात्मानं नित्यं जानन्न व्यव्यथे स्वामिनारायणाय स्वाहा तदा सुदर्शनं चक्रं स्थितं तदवनाययत् तत्तां कृत्यां पुरा दग्ध्वा पृष्ठलग्नं मुनुरभेत् स्वामिनारायणाय स्वाहा चक्राग्निना दह्यमानो मुनिश्चक्रे पलायनं प्राणान् रिरक्षिषुः स्वीयान् स बभ्राम दिशो दश स्वामिनारायणाय स्वाहा यत्र यत्र मुनिः प्रायात् तत्र तत्र सुदर्शनं
तमन्वगच्छच्छायेव मृत्युर्वा देहिनं यथा स्वामिनारायणाय स्वाहा पाताले चान्तरिक्षेऽपि दिक्पालानां च धामसु कञ्चित्रातारमप्राप्तो ब्रह्मणं शरणं ययौ स्वामिनारायणाय स्वाहा नाहं समर्थस्त्रातुं त्वामित्युक्तो ब्रह्मणापि सह शङ्करं शरणं प्रायात् सोऽपि प्राह विरिञ्चिवत् स्वामिनारायणाय स्वाहा त्रायस्वेत्यार्तनादेन ध्वनयन्नम्बरं ततः वैकुण्ठे हरिमभ्येत्य प्रणम्य प्राह पाहि मां स्वामिनारायणाय स्वाहा त्वद्भक्तस्याप्यकरवमपराधमबुद्धितः क्षान्त्वा तं कृपया नाथ चक्रमां पातुर्मर्हसि स्वामिनारायणाय स्वाहा इत्युक्तवन्तं तं प्राह हरिनिर्माणवल्लभः अहं भक्तपराधीनो न स्वतन्त्रोऽस्मि निष्ठितं स्वामिनारायणाय स्वाहा नाहं समर्थो मद्भक्तद्रोहिणां रक्षणे ततः तमेव शरणं गच्छ स त्वां चक्रादविष्यति स्वामिनारायणाय स्वाहा इत्युक्तः स महाकष्टं प्राप्तो मानवशान्मुनिः सद्यो मानं विहायैव राजानं शरणं ययौ स्वामिनारायणाय स्वाहा दूराद्विलोक्य स नृपं पाहि पाहीत्युदीरयन् तं क्षत्रमपि साष्टाङ्गं प्रणनाम कृताञ्जलिः स्वामिनारायणाय स्वाहा ततो राजा हरिश्चक्रं स्तुत्वा तद्भयतो मुनिं मोचयामास कृपया तमानर्च सादरं स्वामिनारायणाय स्वाहा इत्थं मानेन सुमहत् कष्टं दुर्वाससा द्विज प्राप्तं सर्वभयेनापि तं भक्तो दुरतस्त्यजेत् स्वामिनारायणाय स्वाहा एवमन्येऽपि बहवो राजान ऋषयस्तथा मानेन लेभिरे कष्टं महच्चापयशो भुवि स्वामिनारायणाय स्वाहा लोभाद्यैर्भूभीतानां मित्थं ते कीर्तिता मया कथा वसिष्ठमुख्यानां संक्षेपेण द्विजोत्तम स्वामिनारायणाय स्वाहा सावधानैरतो भक्तिर्दूरादेते महारयः हातव्यास्तेन भक्तिः स्यान्निर्विघ्नेष्टफलप्रदा स्वामिनारायणाय स्वाहा सुव्रत उवाच स्वामिनारायणाय स्वाहा इति तस्य वचो निशम्य रष्टो द्विजवर्यः स बभूव भक्तसङ्गैः सकलैः सह तं ततो ववन्दे हृदये तच्च ददत् स्वधर्मनिष्ठः स्वामिनारायणाय स्वाहा इति श्रीमत्सत्सङ्गीजीवने नारायणचरित्रे धर्मशास्त्रे द्वितीयप्रकरणे मानेन दक्षदुर्वाससोः पराभवनामा पञ्चदशोऽध्यायः स्वामिनारायणाय स्वाहा अथ द्वितीयप्रकरणे षोडशोऽध्यायः सुव्रत उवाच स्वामिनारायणाय स्वाहा तत्रोत्सवे समायाता भाण्डीरपुरतो नृप प्रार्थयन् स्वपुरं नेतुं हरिं राजकुमारकः स्वामिनारायणाय स्वाहा भक्तैः परिवृतस्सोऽथ तेषां प्रियचिकीर्षया भाण्डीरपुरमभ्यायात् कपिलाषष्ठिका दिने स्वामिनारायणाय स्वाहा तं व्याघ्रजिद्राजपुत्रः श्रद्धावानतिशुद्धधिः मूलजिद्देशजित्प्रिया पर एव शिशिविरे स्वामिनारायणाय स्वाहा देवरामादयो विप्रास्तं चासेवन्तभक्तितः अन्ये च बहवो वैश्याः शूद्रा योषाश्च शक्तितः स्वामिनारायणाय स्वाहा तत्र भाद्रपदामायां ब्राह्मणांस सहस्रशः यथेष्टं भोजयामास पितृर्देशेन वर्णिराट् स्वामिनारायणाय स्वाहा अथापराह्णः समये सभा तत्राभवच्छुव दिव्यसिंहासने रेजे तन्मध्ये स सतां पतिः स्वामिनारायणाय स्वाहा प्रौढाकृतिः समवपुः पद्मच्छदसमेक्षणः दीर्घबाहुर्घनश्याम सस्मितास्य सरोरुह स्वामिनारायणाय स्वाहा पीनां सह कम्बुकण्ठश्च सुनासश्च विशालरुत् वलिवल्गूदरः सौम्यो निम्ननाभिरुदग्रपात् स्वामिनारायणाय स्वाहा ऊर्ध्वपुण्ड्रं ललाटे च तुलसीमालिके कले दधत्सिताम्बरधरो वर्णिवेशमनोहरः स्वामिनारायणाय स्वाहा भक्तैश्चन्दनपुष्पस्रक् शेखरादिभिरर्चितः दधद्दक्षिण पाणौ च तुलसीकाष्ठमालिकां स्वामिनारायणाय स्वाहा करुणार्द्रदृशा भक्तान् पश्यन् सपरितो निजान् हर्षयामास भगवान् निजवक्त्रार्पिते क्षणान् स्वामिनारायणाय स्वाहा निषेदुस्तस्य पुरतस्त्यागिनो मुनयो
मुनयः प्रभोः तांश्चाभितो नरा नार्यः स्वस्वमर्यादयाखिलाः स्वामिनारायणाय स्वाहा तूष्णीं तेषु पविष्टेषु स्ववचोऽमृतलिप्सुषु सर्वेषु भक्तसङ्घेषु स उच्चे मधुरं वचः स्वामिनारायणाय स्वाहा श्रीनारायणमुनिर्वाच स्वामिनारायणाय स्वाहा शृण्वन्तु सर्वे गृहिणस्त्यागिनश्च वचो मम वदामि ननु युष्माकं श्रेयस्कृत् सर्वथा सदा स्वामिनारायणाय स्वाहा अहिंसेव परो धर्म इति वेदानुशासनम् अस्तीति सर्वथा वर्जा हिंसां सर्वमदाश्रितैः स्वामिनारायणाय स्वाहा वपुषा वचसा क्वापि मनसा वापि देहिनः कस्यापि नैव कर्तव्यो द्रोहो निजहितेप्सुभिः स्वामिनारायणाय स्वाहा देवोद्देशेन यज्ञेऽपि हिंसा कार्या न कर्हिचित् श्रोत्रामण्यामपि सूराग्रहकार्यो न मामकैः स्वामिनारायणाय स्वाहा यस्मै देवाय देव्यै वा सुरामांसार्पणं भवेत् यदग्रे जीवहिंसा च स्यात् समान्यो न सा न च स्वामिनारायणाय स्वाहा तयोर्व्रतं न कर्तव्यं न तन्मत्र जपस्तथा अनापदी न कर्तव्या ताभ्यानतिरपि क्वचित् स्वामिनारायणाय स्वाहा न श्रव्या नैव पाठ्याश्च ग्रन्थाः कौलार्णवादयः ऊर्ध्वाम्नायो वेदबाह्यो भवतीत्यवगम्यतां स्वामिनारायणाय स्वाहा मया निषिद्धमेतद्ये कुर्वीरन्भुवि मानवः तेषां हेयः प्रसङ्गोऽपि मदीये परापदं विना स्वामिनारायणाय स्वाहा अद्य प्रभृति ये केऽपि मन्निषिद्धमिदं नराः आचरिष्यन्ति तेषां वै वंशच्छेदो भविष्यति स्वामिनारायणाय स्वाहा धननाशो राज्यनाशः प्रतिष्ठाहीनता तथा भविष्यत्ययशो भूरि तेषां मामवजानतां स्वामिनारायणाय स्वाहा तेषां पुमर्थ एकोऽपि न सेत्स्यति कदाचन मृत्वा ते निरयान् घोरान् यास्यन्त्यत्र न संशयः स्वामिनारायणाय स्वाहा सूरत उवाच स्वामिनारायणाय स्वाहा इति श्रुत्वा हरेर्वाक्यं व्याघ्रजेन्द्रुपतिः सुधिः नत्वा तं प्राञ्जलिः प्रोचे तत्पादेकदृढाश्रयः स्वामिनारायणाय स्वाहा कुलाचारोपपन्नं नो नवरात्रवतं हरे अस्ति देव्या वार्षिकं तत्प्रातरारभ्य सङ्गतं स्वामिनारायणाय स्वाहा कर्तव्यं वा न कार्यं तस्माद्भिस्त्वदुपाश्रितैः तत्र क्वचित् क्वचित् हिंसा सूरापानं च दृश्यते स्वामिनारायणाय स्वाहा यदत्र युक्तं तद्ब्रूहि त्वं हि धर्मप्रवर्तकः इत्युक्तस्तेन भगवानिदं प्रोवाच युक्तकृत् स्वामिनारायणाय स्वाहा श्रीनारायण मुनिरुवाच स्वामिनारायणाय स्वाहा राजसास्तामसा देवाः सूरा मांसाशनं नृप कुर्वन्ते सात्विकानेव देवादेव्यश्च कर्हिचित् स्वामिनारायणाय स्वाहा पार्वती सात्विकी देवी यथा लक्ष्मीश्च वेदसूः धर्मज्ञानतपो योगवैराग्यादिगुणोर्जिता स्वामिनारायणाय स्वाहा अस्माकं सा तु पूज्यास्ति शङ्कर प्राणवल्लभा नवरात्रव्रतं तस्या भवतीत्यवगम्यतां स्वामिनारायणाय स्वाहा सात्विकानां तु देवानां देवीनां च नराधिप व्रतार्चादिविधातव्यं नेतरेषां तु कर्हिचित् स्वामिनारायणाय स्वाहा पार्वत्या न प्रिया हिंसा सह पत्या तपोरतेः ततग्रेऽपि च तां ये तु कुर्युस्ते यसुरा नरः स्वामिनारायणाय स्वाहा अतस्तस्याव्रते राजन् मद्यमांसार्चनान्वितः कुलाचारः क्वचित् स्याच्चेत् तं त्वधर्ममवेहि वै स्वामिनारायणाय स्वाहा जीवहिंसां भवेद्यत्र सूरापानं च यत्र वा व्यभिचारो भवेद्यत्र त्याज्यो धर्मः सद्दूरतः स्वामिनारायणाय स्वाहा धर्माभासो ह्यधर्मोऽसौ तत्त्यागे नास्ति पातकं त्यागोऽस्य परमो धर्मः सच्छास्त्रप्रमितो नघः स्वामिनारायणाय स्वाहा क्षुद्रा देवाश्च देव्यो वा ये स्युर्मद्यामिषः प्रियाः तामसानां न कर्तव्यं व्रतं तेषां च पूजनं स्वामिनारायणाय स्वाहा सात्विकानां वैष्णवानां भवता मामुपेयुषां हिंसाप्रियसुरार्चादिनोचितं हि मुमुक्षतां स्वामिनारायणाय स्वाहा अधर्मस्य प्रिया हिंसां यहिंसा धर्मवल्लभा अधार्मिकाणाम् आद्येष्टा धार्मिकाणां तथेतरा स्वामिनारायणाय स्वाहा
तामसेभ्यो न भेतव्यं भक्तैः कृष्णस्य कर्हिचित् यतः स कालमायादेरप्यस्त्येव नियामकः स्वामिनारायणाय स्वाहा निन्दा तु नैव कर्तव्या तेषां तत्सेविनां तथा शाक्तिः साकं विवादश्च न कर्तव्यो हि मामकैः स्वामिनारायणाय स्वाहा सुव्रत उवाच स्वामिनारायणाय स्वाहा श्रुत्वैतद्भगवद्वाक्यं नृपतिर्नष्टसंशयः ओमिति प्रतिजग्राह तदाज्ञां शिरसा नृप स्वामिनारायणाय स्वाहा ब्राह्मणास्तं तदा नत्वा प्रोचुर्नारायणं प्रभुं नवरात्रव्रते किञ्चित् प्रष्टव्यं नः शृणु प्रभो स्वामिनारायणाय स्वाहा वयं हि वैष्णवाः सर्वे भवामस्त्वत्पदाश्रयाः व्रतं तामसदेवानां प्रायशो नैव कुर्महे स्वामिनारायणाय स्वाहा कुर्वन्ति बाह्यतः केचित् कुलधर्मवशाद्वजः तेप्यद्यः दिनतः स्वामिन् न करिष्यन्ति तत्किल स्वामिनारायणाय स्वाहा किन्त्वस्मज्जीविका तत्र भवतीति जगत्पदे पूजापाठस्थापनादिकारणीयं तु विद्यते स्वामिनारायणाय स्वाहा तत्कुर्याम न वा देव ब्रूह्य तन्नो यथोचितम् इति तान् वदतो विप्रान् नीलकण्ठो ब्रवीद्वच स्वामिनारायणाय स्वाहा जीविकावृत्तये स्वस्य पारतन्त्रेण वा द्विजाः चण्ड्यर्चायाः पूजनादिकारणीयं च बाह्यतः स्वामिनारायणाय स्वाहा आपद्यनन्यगतिके हि कृते वा तत्र कारिते प्रायश्चितं विधातव्यं यथार्हं तस्य शुद्धये स्वामिनारायणाय स्वाहा यजमानेन विदितं व्रतं चान्द्रायणं तु तैः निमित्तान्तरमुद्दिश्य कर्तव्यं स्वाघनुत्तये स्वामिनारायणाय स्वाहा विद्याच्चेद्यजमानस्त तर्ह्यसोमाननष्टधिः स्वाश्रितस्य हरिद्वृत्तिं तद्रुप्तं कार्यमेव तत् स्वामिनारायणाय स्वाहा सुव्रत उवाच स्वामिनारायणाय स्वाहा श्रुत्वेति भगवद्वाक्यं प्राप्तापत्कालनिर्गमाः प्रसन्ना ब्राह्मणा भूयः पप्रच्छुस्तं नरेश्वर स्वामिनारायणाय स्वाहा ब्राह्मणा ऊचुः स्वामिनारायणाय स्वाहा महारोगिः पीडितानां भूतप्रेतादिभिस्तथा बालवृद्धग्रहाद्यैश्च किं जप्यं तन्निवृत्तये स्वामिनारायणाय स्वाहा देहावसानसमये किञ्च जप्यं जनैः प्रभो उत्तमैव गतिर्यस्मिन् जप्ये स्यादपि पापिनां स्वामिनारायणाय स्वाहा सकामेर्वापि निष्कामेर् यज्जप्तं स्तोत्रमीश्वरं वाञ्छितार्थं प्रयच्छेत तत्कृपया वक्तुमर्हसि स्वामिनारायणाय स्वाहा सुव्रत उवाच स्वामिनारायणाय स्वाहा इत्थन्नारायणमुनिः सम्पृष्टस्तेर्द्विजन्मभिः अब्रवीन्नृपते वाचा हर्षयन्नखिलं सदः स्वामिनारायणाय स्वाहा श्रीनारायणमुनिरुवाच स्वामिनारायणाय स्वाहा शृणुतु ब्राह्मणाश्चान्ये सर्वे शृण्वन्तु मद्वचः स्तोत्रं श्रेयस्करं वच्मि सर्वस्तोत्रशिरोमणिं स्वामिनारायणाय स्वाहा भारते दानधर्मेषु विष्णोर्नाम सहस्रकं भीष्मो युधिष्ठिरं प्राह जप्यं तदिति मे मतं स्वामिनारायणाय स्वाहा अर्थाः सर्वेऽपि सेत्स्यन्ति तावदेव द्विजोत्तमः तस्मात् सर्वेषु कार्येषु जप्यमेतज्जनैः सदा स्वामिनारायणाय स्वाहा तथा श्रीमद्भागवत प्रोक्तं नारायणात्मकं कवचं जपनीयं च सर्वोपद्रवनाशनं स्वामिनारायणाय स्वाहा यथा कार्यं यथा वित्तं पुरश्चरणमेतयोः दृष्ट्वान् विधानं कर्तव्यं पुरश्चरणपद्धतौ स्वामिनारायणाय स्वाहा यथा विधि कृते तस्मिन् कार्यसिद्धिर्भवेन् नृणाम् एतद्वयं ततो जप्यं सर्वैरेव द्विजातिभिः स्वामिनारायणाय स्वाहा कस्मिंश्चिदपि कार्योऽत्र क्षुद्रमन्त्रास्तु कर्हिचित् सद्यः फला अपि जनेर्न जप्तव्या मदाश्रितैः स्वामिनारायणाय स्वाहा मद्यमांसप्रिया देवा राजसास्तामशाश्च ये जप्या न तेषां मन्त्राश्च मोक्षाङ्कुरनिकृन्तनाः स्वामिनारायणाय स्वाहा एताञ्च पन्तिं ते नूनं भुक्त्वेव निर्यान् बहून्
प्राप्नुवन्ति पिशाचत्वं डाकिनीत्वं च योषितः स्वामिनारायणाय स्वाहा। एतद्वयं ततः सर्वैः सर्वकार्येषु सर्वदा सकामैर्वापि निष्कामैः पठनीयं द्विजोत्तमाः स्वामिनारायणाय स्वाहा। अथवा हनुमन्मन्त्रो जप्यः सद्यः फलप्रदः यथा विधि यथा शक्तिं ब्रह्मचर्यव्रतस्थितिः स्वामिनारायणाय स्वाहा। सुव्रत उवाच स्वामिनारायणाय स्वाहा इति श्रुत्वा भगवतो वाक्यं ते ब्राह्मणा नृप जनाश्चान्यस भूपालास्तद्गृहीत्वा ववन्दिरे स्वामिनारायणाय स्वाहा। एवमानन्दयन् भक्तान् अन्नकूटोत्सवावधि तत्रोषित्वा ततः प्रायान् मोडग्रामं हरिनृप स्वामिनारायणाय स्वाहा। पथिग्रामेषु भक्तानामेकं द्वे वा दिने वसन् दिनः कतिपयैः प्राप ग्रामं तं सानुगो हरिः स्वामिनारायणाय स्वाहा। तत्रार्चितोऽसो दलजित् प्रधाने क्षत्रप्रवीरेर्दिनपञ्चकं च विधाय वासं सुखदो जनानां ग्रामं ततो गादलयाभिधानं स्वामिनारायणाय स्वाहा। इति श्रीमत्सत्सङ्गीजीवने नारायणचरित्रे धर्मशास्त्रे द्वितीयप्रकरणे तामसदेवव्रतादिनिषेधनाम षोडशोऽध्यायः स्वामिनारायणाय स्वाहा। अथ द्वितीय प्रकरणे सप्तदशोऽध्यायः सुव्रत उवाच स्वामिनारायणाय स्वाहा। नारायणादिभिस्तत्र रथे कारैः समर्चितः शेखपाटमुपेयाय ग्रामं नरपते हरिः स्वामिनारायणाय स्वाहा। लालजिद्रथकारेण साकं मात्रासुतेन च तत्रार्च्यमानः कतिचित् दिनान्यवसदीश्वरः स्वामिनारायणाय स्वाहा। ततो वसन्तपञ्चम्यां भाद्रग्राममुपागतं भगवान् सानुगस्तत्र महोत्सवमकारयत् स्वामिनारायणाय स्वाहा। मूलसुन्दरशर्माद्याः समसेवन्तवाडवाः तत्र वैश्यावृद्धरत्नलब्धदेवादयश्च तं स्वामिनारायणाय स्वाहा। रथकारश्च विश्राम मावरामजिदादयः शूद्राश्च नाथ मुख्यास्तमादरेण शिशिविरे स्वामिनारायणाय स्वाहा। बहवो मिलितास्तत्र भक्ता देशान्तरागताः पुपूजुस्ते च तं प्रीता गन्धपुष्पधनादिभिः स्वामिनारायणाय स्वाहा। अपराह्वे सभा तत्र बभूव महती नृप तन्मध्यपीठे भगवान् निषसाद सुखप्रदः स्वामिनारायणाय स्वाहा। मर्यादया उपविष्टांस्तान् सर्वाननार्पितलोचनान् भक्तानानन्दयन्नूचे वर्णीन्द्रो वचनं हरिः स्वामिनारायणाय स्वाहा। सर्वेषां देहिनां भक्तः कृष्णभक्तिर्विमुक्तिदाः उदेति सा तु सत्संगा नश्यन्त्य सुरसङ्गतः स्वामिनारायणाय स्वाहा। असुराणां ततः सङ्गो नैव कार्यमुमुक्षुभिः लक्षणे निसुते ज्ञेयास्तज्जातिर्नास्ति यत्पृथक् स्वामिनारायणाय स्वाहा। एतत् श्रुत्वा भक्तपतेर्वचनं स्वहितावहं मूलशर्मा विप्रवरस्तं प्रणम्येदमब्रवीत् स्वामिनारायणाय स्वाहा। मूलशर्मोवाच स्वामिनारायणाय स्वाहा। वर्ज्यसङ्गा स्वया प्रोक्ता असुराये जगत्पते लक्षणानि बुभुत्सामस्तेषां वयमिहाञ्जसा स्वामिनारायणाय स्वाहा। तानि त्वं कृपया स्वामिन् वक्तुमर्हसि सर्ववित् इति संचोदितस्तेन विप्रेण हरिरब्रवीत् स्वामिनारायणाय स्वाहा। श्रीनारायणमुनिर्वाच स्वामिनारायणाय स्वाहा। कृष्णकृष्णावताराणां तद्भक्तानां जवाडव द्रोहाचरणमित्येतन्मुख्यं लक्षणमासुरं स्वामिनारायणाय स्वाहा। तच्च स्वाभाविकं ह्येव तेषामित्यवधार्यतां ज्ञेयं चान्यद्बाह्यतस्तु भक्त्याटोपप्रदर्शनं स्वामिनारायणाय स्वाहा। कृष्ण तद्भक्तमाहात्म्य चरित्रेष्वद्भुतेष्वपि दोषदृष्टिरिति ज्ञेयम् अन्यच्चासुरलक्षणं स्वामिनारायणाय स्वाहा। हिंसासुरापलप्रेष्ठ देवदेवेषु निश्चला इष्टधिस्तन्मन्त्रजपस्तदर्चा तद्वत्क्रिया स्वामिनारायणाय स्वाहा। तदीयग्रन्थपठनश्रवणादिप्रसक्तता तद्दीक्षाधारणं चेति लक्ष्माण्यमरविद्विषां स्वामिनारायणाय स्वाहा। बुद्धिपूर्वं जीवहिंसा सुरापानं पलाशनं
स्वीयेतरस्त्रीगमनं लक्षणं विद्धि चासुरं स्वामिनारायणाय स्वाहा उद्धतत्वं च कामेन रुषा लोभेन वा द्विज मानेन वा मदेनापि लक्षणं ह्यासुरं हि तत् स्वामिनारायणाय स्वाहा रसास्वादे लोलुप्पत्वं वर्णसङ्करकारिता स्ववर्णाश्रमधर्मस्य बाह्यतश्च प्रदर्शनं स्वामिनारायणाय स्वाहा एवमादीनि लक्ष्माणि ज्ञातव्यानि सुरद्विषां संक्षेपेण मयोक्तानि येषु स्युस्तानि ते सुराः स्वामिनारायणाय स्वाहा सङ्गस्तेषां न कर्तव्यः कृष्णभक्तेरनापदि ये करिष्यन्ति ते भ्रष्टा भाव्यः स्वश्रेयसोध्वनः स्वामिनारायणाय स्वाहा सुव्रत उवाच स्वामिनारायणाय स्वाहा इति शिक्षावचः श्रुत्वा मूलशर्मा हरेर्द्विजः सदहस्थाश्चेतरे भक्ताः प्रत्यगृह्णंस्तथेति तत् स्वामिनारायणाय स्वाहा एवं शिक्षावचोभिः स्वान् बोधयन् प्रत्यहं प्रभु दिनान्योषित्वा षट् तत्र ययावम्बुधिखाण्डिकां स्वामिनारायणाय स्वाहा नोभिरुत्तीर्यतां प्रायादञ्जाराख्यं पुरन्ततः पुपूजुः कचराद्यास्तं तत्र विप्रा महामुदः स्वामिनारायणाय स्वाहा दीनान्युषित्वा कतिचित् स तत्र स्वामी भुजङ्गाख्यपुरं ततो गत् सद्धर्मसंस्थापन उद्यतो सा वधर्ममूलोत्खनने पटीयान् स्वामिनारायणाय स्वाहा सम्प्राप्तमाकर्ण्य च पौरभक्ता विचित्रवादीत्ररवैः सहाशु यानैरथाश्वादिभिराभ्युपेत्य दृष्ट्वा च साष्टाङ्गममुं प्रणेमुः स्वामिनारायणाय स्वाहा तान्मानयित्वानुगतान् यथार्हं विचित्रयानेषु निषादयित्वा भक्तान् स्वयं सेन्धववर्यमीश आरोह्यते हि साकमुपाविशत् तत् स्वामिनारायणाय स्वाहा तत्र सुन्दरजितो निकेतने त्वष्टुरात्मवसतिं चकारसः स्वानुगांश्च समवासयत्पुरे भक्तवेश्मसु यथार्हमीशिता स्वामिनारायणाय स्वाहा इति श्रीमत्सत्सङ्गीजीवने नारायणचरित्रे धर्मशास्त्रे द्वितीयप्रकरणे असुरलक्षणभुजङ्गपुरागमन नाम सप्तदशोऽध्यायः स्वामिनारायणाय स्वाहा वर्णिवेशरमणीयदर्शनं मन्दहासरुचिराननाम्बुजं पूजितं सुरनरोत्तमेर्मुदा धर्मनन्दनमहं विचिन्तये ओम श्री कृष्णाय नमः ओम श्री स्वामिनारायणाय ओम नमः श्री वासुदेवाय नमः ओम श्री स्वामिनारायणाय नमः ओम श्री नरनारायणाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री प्रभवे नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री भक्तिधर्मात्मजाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री अजन्मने नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री कृष्णाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री नारायणाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री हरये नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री हरि कृष्णाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री घनश्यामाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री धार्मिकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री भक्तिनंदनाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री व्रतधराय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री शुद्धाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री राधा कृष्ण इष्ट देवताय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री मरुत्सुतप्रियाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा काल भैरवाद्यति भीषणाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा देवेन्द्रियाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा सीताहाराय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा तीव्रवैराग्याय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री आस्तिकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री योगेश्वराय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री योगकला प्रवृत्ते नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री धैर्यवते नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री ज्ञानिने नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री परमंसाय नमः ओम श्री स्वामिनारायणाय
स्वामिनारायणाय ओम स्वाहा श्री तीर्थकृते नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री तीर्थिकाच्युताय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री क्षमानिधे नमः ओम श्री स्वामिनारायणाय स्वाहा ओम सदोनिद्राय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री ध्यानिष्ठाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री तपप्रियाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा सिद्धेश्वराय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा स्वतंत्राय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री ब्रह्म विद्या प्रवर्तकाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा पाषण्डोच्छेदन पटवे नमः ओम श्री स्वामिनारायणाय स्वाहा स्वस्वरूपाचल स्थिते नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा प्रशांत मूर्तये नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री निर्दोषाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री सुरगुरुवादि मोहनाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री कारुण्यनयनाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री उद्वार्त प्रवर्तकाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री महाव्रताय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री साधुशीलाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा साधु विप्र प्रपूजकाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री अहिंसा यज्ञ प्रस्तोत्रे नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा साकार ब्रह्म वर्णनाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री स्वामिनारायणाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री स्वामिने नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री काल दोष निवारकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम सत्शास्त्र व्यसनाय नमः ओम श्री स्वामिनारायणाय स्वाहा सद्य समाधि स्थितिकारकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री कृष्णार्चा स्थापन कराय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री कौलद्विषे नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री कलितारकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री प्रकाश रूपाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री निर्दम्भाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा सर्वजीव हितावहाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री भक्ति संपोषकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री वाग्मिने नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री चतुर्वर्ग फलप्रदाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री निर्मत्सराय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री भक्तवर्मणे नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री बुद्धिदात्रे नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री अतिपावनाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा बद्धृते नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री ब्रह्मधाम दर्शकाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा अपराजिताय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री आसमुद्रांत सत्कीर्तये नमः ओम श्री स्वामिनारायणाय स्वाहा संस्कृति मोचनाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री उदाराय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री सहजानंदाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा साध्वी धर्म प्रवर्तकाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा कंदर्प दर्प दलनाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री वैष्णव कृतकारकाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा पंचायतन सन्मानाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री नैष्ठिक व्रत पोषकाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा प्रगल्भाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री निस्पृहाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा सत्य प्रतिज्ञाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री भक्तवत्सलाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री अरोषणाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री दीर्घदर्शिने नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा षडूर्मि विजय क्षमाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा निरंकृते नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री अद्रोहाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री रुजवे नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री सर्वोपकारकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री नियामकाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री उपशमस्थितये नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा विनयवते नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री गुरुवे नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री जातवैरिणे नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री निर्लोभाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा महापुरुषाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री आत्मदाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा अखंडितार्ष मर्यादाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री व्यास सिद्धांत बोधकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री मनोनिग्रह युक्तिज्ञाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा यमदूत विमोचकाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा पूर्णकामाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा सत्यवादिने नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा गुणग्राहिणे नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री गतस्मयाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा सदाचार प्रियधराय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री पुण्य श्रवण कीर्तनाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा सर्वमंगल सद्रूप नाना गुण विचेष्टिताय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा स्वामिनारायणाय स्वाहा ओम श्री स्वामिनारायणाय ओम श्री स्वाहा स्वामिनारायणाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा स्वामिनारायणाय नमः ओम श्री स्वामिनारायणाय स्वाहा इति श्री जनमंगल नामावली समाप्ता। स्वामिनारायण भगवान की जय। जय सद्गुरु स्वामी
પ્રભુ જય સદગુરુ સ્વામી સહજાનંદ દયાળુ સહજાનંદ દયાળુ બળવંત બહુનામી પ્રભુ જય સદગુરુ સ્વામી ચરણ સરોજ તમારા બંધુ કર જોડી પ્રભુ વંદુ કર જોડી ચરણે શીશ ધરાથી ચરણે શીશ ધરાથી દુઃખ નાખ્યા તોડી પ્રભુ જય સદગુરુ સ્વામી નારાયણ નરવ્રાતા દ્વિજ કુળતનુ ધારી પ્રભુ દ્વિજ કુળતનુ ધારી પામર પતિત ઉધાર્યા પામર પતિત ઉધાર્યા અગણિત નર નારી પ્રભુ જય સદગુરુ સ્વામી નિત્ય નિત્ય નૌતમ લીલા કરતાય અવિનાશી પ્રભુ કરતાય અવિનાશી 68 તીરથ ચરણે 68 તીરથ ચરણે કોટી ગયા કાશી પ્રભુ જય સદગુરુ સ્વામી પુરુષોત્તમ પ્રગટનું જે દર્શન કરશે પ્રભુ જે દર્શન કરશે કાળ કર્મથી છૂટી કાળ કર્મથી છૂટી કુટુંબ સહિત તરશે પ્રભુ જય સદગુરુ સ્વામી આયવસર કરુણા નિધિ કરુણા બહુ કીધી વાલે કરુણા બહુ કીધી મુક્તાનંદ કહે મુક્તિ મુક્તાનંદ કહે મુક્તિ સુગમ કરી સીધી પ્રભુ જય સદગુરુ સ્વામી જય સદગુરુ સ્વામી પ્રભુ જય સદગુરુ સ્વામી સહજાનંદ દયાળુ સહજાનંદ દયાળુ બળવંત બહુનામી પ્રભુ જય સદગુરુ સ્વામી બોલો સ્વામિનારાયણ ભગવાનની જય। अगर ये वीडियो आपको पसंद आया हो तो लाइक करें और शेयर करना मत भूलिए। सब्सक्राइब करें सरदार कथा चैनल को और बेल आइकॉन पर क्लिक करना मत भूलिए लेटेस्ट वीडियो सबसे पहले पाने के लिए।